रघुवंश महाकाव्यस्य प्रथम द्वितीय तृतीय सर्गाणां संक्षेपं वृत्तं दृष्टवन्तः। अनन्तरं साक्षात् चतुर्थ सर्गस्य प्रथमं श्लोकं वयं पठितवन्तः। अतः पुनः स्मारणदृष्ट्या एकवारं प्रथमं श्लोकं पश्यामः, तस्य इतोपि किञ्चित् विवरणं कृत्वा अनन्तरम् अग्रिमं श्लोकं प्रति गच्छामः। सराज्यं गुरुणा दत्तं प्रतिपत्याधिकं बभौ दिनान्ते निहितं तेजः सवित्रेव हुताशनः। सः रघुः गुरुणा पित्रा दिलीपेन दत्तं राज्यं प्रतिपद्य स्वीकृत्य प्राप्य अधिकं भवौ पूर्वतन अपेक्षया तस्य तेजः अधिकं जातः। कथमिव इति कालिदासः उदाहरणं ददाति। हुताशनः इव। हुताशनः नाम अग्निः। यथा अग्निः दिनान्ते सायंकाले सवित्रा निहितं तेजः प्रतिपद्य, सवित्रा सूर्येण निहितं तेजः यत् दत्तम् अथवा स्थापितम् अस्ति तेजः, तत् प्रतिपद्य तत् स्वीकृत्य तत् प्राप्य हुताशनः अग्निः अधिकं भवौ पूर्वतन अपेक्षया तस्य प्रकाशः इतोपि अधिकः जातः इति उदाहरणं दत्तवान् इति दृष्टवन्तः। तत्र उपमालङ्कारः अस्ति इत्यपि वयं परिशीलितवन्तः गतवर्गे। इदानीं द्वितीय श्लोकं प्रति गमनात् पूर्वम् अत्र प्रथमश्लोके स राज्यं गुरुणा दत्तम् इति अस्ति। कदा, कथं, किमर्थं दत्तवान् इत्यादिकम् अपेक्षितमस्ति। सः विषयः पूर्वस्मिन् सर्गे नाम तृतीय सर्गे उक्तः अस्ति। तृतीय सर्गे अन्तिम श्लोके कालिदासः वर्णयति। दिलीपः वानप्रस्थाश्रमं गच्छति, तत्पूर्वं पुत्राय स्वकीयं दायित्वं नाम राज्यपरिपालन दायित्वं, प्रजारक्षण दायित्वं युवराजाय ददाति इति वर्णयति। तत्र दिलीपस्य वैशिष्ट्यं रघुवंशजानां वैशिष्ट्यमपि कालिदासः वर्णयति। इतोपि पूर्वम् एकः श्लोकः अस्ति। अथ स विषय व्यावृत्तात्मा यथा विधिसूनवे नृपतिककुदं दत्त्वा यूने सितातप वारणं मुनिवनतरुच्छायां देव्या तया सह शिश्रिये गलितवयसां इक्ष्वाकूनाम् इदं हि कुलव्रतम्
अन्तिमपादे कालिदासः वदति कुलव्रतम् अस्ति, इदं कुलव्रतम्। अत्र सूर्यकुल जातानां सर्वेषां व्रतम् अस्ति। किं व्रतम् अस्ति? गलितवयसाम् इक्ष्वाकूनां। केषां कुलम्? इक्ष्वाकूनां कुलम्। इक्ष्वाकूनां कुलव्रतं किमस्ति इति चेत् गलितवयसां यदा वार्धक्यदशा भवति तदा मुनिवनतरुच्छायां शिश्रिये। तत्र दिलीपः आश्रयणं कृतवान्। कस्य आश्रयणं कृतवान् अथवा आश्रितवान्? काम् आश्रितवान्? मुनिवनतरुच्छायाम् इति। मुनिवन भूमिं गतवान्, आश्रितवान्। कया सह? देव्या तया सह। देव्या सुदक्षिणया सह दिलीपः मुनिवनतरुच्छायां शिश्रिये आश्रितवान्। कदा? बाल्यकालेन, गलितवयसां। यदा सः वार्धक्यदशां प्राप्तवान् तदा सः वानप्रस्थाश्रमम् आश्रितवान् इत्यर्थः। तद् पूर्वं यदा वानप्रस्थाश्रमं करोमि, प्रविशामि इति यदा निश्चयं कृतवान् तत्पूर्वं दिलीपस्य दायित्वमस्ति राज्यपरिपालनं, प्रजारक्षणम् इति दायित्वमस्ति। अतः तं दायित्वं तस्य पुत्राय ददाति। तदेव कालिदासः उक्तवान् अस्ति, यथा विधि, यथा नियमः अस्ति। यथा नियमं नाम पुत्र राजा अस्ति, महाराजः अस्ति। राजा किं करोति? तस्य वानप्रस्थगमन पूर्वं तस्य राज्यं तस्य पुत्राय दत्वा भवान् परिपालनं करोतु, अहं वानप्रस्थाश्रमं गच्छामि इति दत्वा करोति। यथा विधि सूनवे पुत्राय नृपति ककुदं सितातप वारणं। सित नाम श्वेत, आतपः वयं जानीमः सूर्यप्रकाशः इत्यर्थः। तस्य वारणं करोति नाम आतपत्रं छत्रम् इत्यर्थः अर्थः। श्वेतच्छत्रं, श्वेतच्छत्रं किमस्ति? चिह्नम् अस्ति, राजचिह्नम् अस्ति। तदेव नृपति ककुदं। नृपतिः नाम राजा, अत्र ककुदं नाम चिह्नं, राजचिह्नं। सिंहासनं राजचिह्नम् अस्ति, श्वेतच्छत्रं राजचिह्नम् अस्ति, धर्मदण्डः राजचिह्नम् अस्ति। एतत् सर्वं राजचिह्नम् अस्ति। अतः अत्र सितातपवारणं श्वेतच्छत्रं यूने, युवकः अस्ति रघुः, यूने सूनवे दत्वा। अतः प्रथमं स्वकीयं दायित्वं पुत्राय दत्वा अनन्तरं वानप्रस्थं वनं प्रति सः गच्छति। किमर्थम् एवं करोति? केवलं दिलीपः इति न, तस्य पूर्वजाः अपि एवमेव कृतवन्तः। अतः इक्ष्वाकूनाम् इदं कुलव्रतम् अस्ति। यदा वार्धक्यदशा भवति तदा राज्यपरिपालनं पुत्राय दत्वा समर्पणं कृत्वा भवान् करोतु इति दायित्वं दत्वा ते वानप्रस्थं गच्छन्ति इति। एषः विषयः प्रथमः सर्गे एव कालिदासेन उक्तः। प्रथमः सर्गे
सोऽहमाजन्म शुद्धानाम् इति आरम्भं कृत्वा तत्र एकः श्लोकः अस्ति शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम् इति। तत्र शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते तनुत्यजाम्। यदा बाल्यकालः अस्ति तदा सम्यक् अध्ययनं कुर्वन्ति। शैशवे अभ्यस्तविद्यानां केवलं दिलीपः इति न, सूर्यकुले जाताः सर्वे महाराजाः राजानः किं कुर्वन्ति? शैशवकाले ते अध्ययनं कुर्वन्ति, शास्त्र अध्ययनं कुर्वन्ति। अनन्तरं शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां, यौवन दशायां लोकव्यवहारं सर्वं कुर्वन्ति, विषय अनुभवं कुर्वन्ति। अनन्तरं वार्धक्यकाले किं कुर्वन्ति? विषयात् निवृत्तिं प्राप्य वानप्रस्थाश्रमं गच्छन्ति। वार्धके मुनिवृत्तीनां, मुनिजनाः किं कुर्वन्ति? तपः आचरन्ति। अतः तादृशम् आश्रमे वनप्रदेशे ते कार्यं कुर्वन्ति। यथा मुनयः कुर्वन्ति तथा। अतः वार्धके मुनिवृत्तीनाम् अन्तिमे कथं प्राणत्यागं कुर्वन्ति? योगेन अन्ते तनुत्यजाम्। शरीरस्य त्यागं ते कुर्वन्ति योगमार्गेण। ते सर्वे योगिनः सन्ति, योगमार्गेण शरीरत्यागं कुर्वन्ति। एते स्वभावाः सर्वेषां सूर्यकुलजातानां महाराजानां गुणाः, स्वभावगुणाः इति आरम्भे एव वर्णितवान्। अत्रापि विषयव्यावृत्तात्मा इति शब्दः पदप्रयोगं कृतवान् अस्ति। विषयानां नाम लोकविषयानाम् अनुभवविषयानां सुखदुःखविषयानाम् अनुभवं कृत्वा वार्धके किं कृतवान्? व्यावृत्तात्मा। तस्मात् निवृत्तः। पूर्वं विषयेषु प्रवृत्तः, इदानीं विषयात् निवृत्तः। विषय व्यावृत्तात्मा सः दिलीपः यथा विधि, यथा करणीयं तथा नियमानुसारं किं कृतवान्? सूनवे कीदृशः अस्ति? सः युवकः अस्ति। यूने सूनवे दत्वा, किं दत्वा? सितातपवारणं। तत् किं? नृपति ककुदं, राजचिह्नम् अस्ति। भवान् इतः परं महाराजः भवति, इतः परं राज्यपरिपालनं भवतः दायित्वं धर्मः अस्ति, तत् करोतु। अहं वनं प्रति गच्छामि इति सः सूनवे दत्वा, नृपति ककुदं सितातपवारणं दत्वा मुनिवनतरुच्छायां शिष्यये। मुनिवनतरुच्छायां वनप्रदेशं नाम अत्र वानप्रस्थ आश्रमम् आश्रितवान्। एकाकी वा? सपत्नीकः, पत्न्या सह, देव्या तया सह। तस्य पत्नी सुदक्षिणा, सुदक्षिणया सह सः वानप्रस्थाश्रमं प्रविष्टवान्। एषः केवलं दिलीपः करोति इति न। एषः विषयः
एषः आचारः केवलं दिलीपस्य इति न सर्वेषाम् इक्ष्वाकूनाम् एतत् व्रतम् अस्ति इदं कुलव्रतम् किमर्थम् एवं कृतवान् हि यतः एतत् इक्ष्वाकूनां कुलव्रतम् वार्धक्यकाले वानप्रस्थाश्रमम् आश्रयन्ति तत्पूर्वं तस्य दायित्वं पुत्राय यच्छन्ति एवमेव दिलीपः कृतवान् गलितवयसाम् इक्ष्वाकूनाम् इदं हि कुलव्रतम् अतः धर्ममार्गेण राज्यपरिपालनं कृतवान् दिलीपः तदनुसृत्य नियमम् अनुसृत्य स्वकीयं राज्यं तस्य पुत्राय रघुकुमाराय दत्तवान् अतः तद अनन्तर श्लोके एव आगच्छति स राज्यं गुरुणा दत्तम् इति गुरुणा दत्तम् इति अस्ति किल कथं दत्तवान् कदा दत्तवान् दिलीपः वनं प्रति गमनात् पूर्वं रघुकुमाराय युवराजाय रघुकुमाराय दत्तवान् राज्यं दत्तवान् राज्यं नाम किं राज्यम् इत्युक्ते किं राज्ञः कर्म महाराजेन यत् कर्तव्यं तत् कर्म तदेव राज्यम् इति उच्यते महाराजेन कर्तव्यं किमस्ति प्रजापरिपालनं नाम कर्म अस्ति अतः केवलं राज्यं नाम एक प्रदेशं दत्तवान् इत्यर्थः न तस्य धर्मः यः अस्ति प्रजापरिपालनधर्मः इति यः अस्ति तं धर्मं भवान् करोतु इति दत्तवान् गुरुणा दिलीपेन एकं तु गुरुः नाम पिता इत्यर्थः महत्वपूर्णः अस्ति आदरणीयः अस्ति सः अतः अत्र गुरुणा इति शब्दः पित्रा इति न उक्तवान् गुरुणा इति महत्वपूर्णः अस्ति अतः महत्वपूर्णः दिलीपः राज्यं दत्तवान् अतः तादृशेन महाराजेन दिलीपेन दत्तं गुरुणा दत्तं तत् राज्यं प्रतिपद्य स्वीकृत्य सः प्राप्य अधिकं बभौ नाम पूर्वमेव सः रघुः वीरः धीरः प्रतापवान् तत्सर्वं सः निरूपितवान् एव यौवनप्राये एव सः निरूपितवान् तृतीयसर्गे कालिदासः वर्णयति यदा दिलीपः यागं करोति यागस्य अश्वं नयति इन्द्रः इन्द्रात् अश्वम् आनयति यागस्य पूर्तिं करोति तादृश प्रभावयुक्तः अस्ति रघुः अतः पूर्वमेव सः तेजस्वी तेजोवान् इदानीं यदा पित्रा दत्तं राज्यं यदा स्वीकृतवान् तस्य शोभा वर्धिता अतः एव अधिकं बभौ इति एवमेव उदाहरणे हुताशनः इति अस्ति अशनं नाम आहारः खादनम् इत्यर्थः अग्नौ वयं यदा हविर्भागं यच्छामः
तत्सर्वं सः स्वीकरोति, खादति नाम सः स्वीकरोति, अनन्तरं यं प्रति वयं दद्मः इदानीं सूर्याय स्वाहा इति कुर्मः इति मन्त्रम् उक्त्वा हविर्भागं यच्छामः अग्नौ, तदा अग्निः किं करोति? हविर्भागं स्वीकरोति, सूर्याय ददाति। अतः सूर्यः किं करोति? देवतानां प्रतिनिधिः अस्ति। यद्यत् वयं दद्मः, यं देवं प्रति दद्मः, तत् सर्वं स्वीकृत्य उचितं देवं प्रति अर्पयति, ददाति। अतः कीदृशः अस्ति हुतासनः? जाज्वल्यमानः अस्ति। तेजस्येव तस्य स्वभावगुणः। इदानीं तस्य तेजः इतोपि वर्धितम् अस्ति। केन कारणेन? सवित्रा निहितं तेजः। सूर्येण स्वकीय शक्तिः समर्पिता। कुत्र? अग्नौ। नाम सः दत्तवान्, अग्नये दत्तवान्। एतस्य प्रमाणं वयं दृष्टवन्तः। वेदे अस्ति, दिनान्ते सायङ्कालेषु, सायङ्कालसमये सूर्यः स्वशक्तिम् अग्नौ स्थापयति इति। अतः स्वभावेन प्रकाशयुक्तः अग्निः इतोपि अधिकं प्रकाशयुक्तः अभवत्। तेन कारणेन सूर्येण स्वतेजः दत्तम् इति कारणेन, निहितं समर्पितम् इति कारणेन। समर्पितम् अथवा निहितं तेजः प्रतिपद्य स्वीकृत्य प्राप्य हुतासनः यथा अधिकं बभौ। पूर्वं तेजोवान् अस्ति, इदानीं तस्य तेजः वर्धितमस्ति इति। अग्नेः स्वभावगुणः कः इत्युक्ते तेजोवान् अस्ति, तेजोमयः अस्ति सः। अनन्तरं रविना सूर्येण यत् दत्तं तेजः तत् स्वीकृत्य तस्य तेजः इतोपि वर्धितम्। अतः पश्यतु, अत्र रघुः, दिलीपः सर्वे सूर्यवंशजाः। अतः तत्र यत्र यत्र साध्यता अस्ति तत्र तत्र सूर्यस्य उल्लेखनं करोति कालिदासः। सवित्रा इति पदेन सूर्येण इति। अतः एते तु सूर्यवंशजाः इति सः अत्र निवेदयति। किन्तु केवलं सूर्यशब्दः वक्तव्यः इति न, उचिते स्थाने उचित शब्दप्रयोगं करोति कालिदासः। तदेव तस्य वैशिष्ट्यम्। एवं प्रथमश्लोके पित्रा दिलीपेन दत्तं राज्यं स्वीकृत्य रघुः इतोपि गुणवान्, सामर्थ्यवान्, तेजोवान् अभवत् इति। अग्निः इव इति दृष्टवन्तः। अत्रैव अन्वयः दत्तः अस्ति। सः गुरुणा दत्तं राज्यं प्रतिपद्य दिनान्ते सवित्रा निहितं तेजः प्रतिपद्य हुताशनः इव अधिकं बभौ इति सर्वं मिलित्वा अन्वयः कृतः अस्ति।
यदा समयः अस्ति पुनः भवन्तः एकवारं परिशीलयन्तु। इदानीम् अग्रिमं श्लोकं प्रति गच्छामः। दिलीपानन्तरं राज्ये तं निशम्य प्रतिष्ठितम् पूर्वं प्रधूमितो राज्ञां हृदयेऽग्निरिवोत्थितः। पदच्छेदं पश्यामः। दिलीपानन्तरं राज्ये तं निशम्य प्रतिष्ठितं पूर्वं प्रधूमितः राज्ञां हृदये अग्निः इव उत्थितः। इदानीम् अस्मिन् श्लोके क्रियासूचकपदानि कानि सन्ति? एकं तु निशम्य निशम्य इति एकमस्ति। प्रतिष्ठितम्, उत्थितः, एतत् सर्वं क्रियासम्बन्धशब्दाः, क्रियां बोधयन्ति एते शब्दाः। अतः क्रियापदेन वयं सम्बन्धं कृत्वा पश्यामः, तदा अर्थबोधः भवति। निशम्य इति अस्ति। निशम्य नाम श्रुत्वा ज्ञात्वा इत्यर्थः। किं ज्ञात्वा? प्रतिष्ठितं ज्ञात्वा। प्रतिष्ठितं, स्थापितं, नियुक्तम् इत्यर्थः। पूर्वस्मिन् श्लोके एव वयं दृष्टवन्तः। इदानीं राज्यपरिपालनकार्ये नियुक्तः रघुः, अतः अत्र तम् इति अस्ति, रघुम् इत्यर्थः। प्रतिष्ठितं रघुम्, रघुं प्रतिष्ठितं रघुं, स्थापितं सिंहासने स्थापितम् इति निशम्य ज्ञात्वा। कुत्र स्थापितं? राज्ये। राज्यं नाम किं? राज्ञः कर्म इति दृष्टवन्तः। राज्ञः कर्म किमस्ति? प्रजापरिपालनं नाम कर्म अस्ति। अतः प्रजापरिपालनकर्मणि प्रतिष्ठितं, स्थापितं, नियुक्तं रघुं निशम्य ज्ञात्वा। नाम इदानीं दिलीपस्य अनन्तरं, दिलीपानन्तरं, दिलीपकालानन्तरम् एतावत् पर्यन्तं दिलीपः राज्यपरिपालनं कृतवान्, प्रजापरिपालनं कृतवान्। इदानीं तस्य अनन्तरं इदानीं कः नियुक्तः अस्ति? कः स्थापितः अस्ति सिंहासने? रघुः स्थापितः। अतः रघुः दिलीपानन्तरं दायित्वं स्वीकृतवान्। राज्यपरिपालन दायित्वं, प्रजापरिपालन दायित्वं स्वीकृतवान् इति निशम्य ज्ञात्वा। के ज्ञातवन्तः? नाम अन्य राज्य नृपतयः ज्ञातवन्तः। ते श्रुतवन्तः, श्रुत्वा ज्ञात्वा। तेषां सन्तोषः वा? तेषां दुःखमस्ति। पूर्वमेव दिलीपः बहु सामर्थ्यवान्, शत्रूणां प्रवेशार्थं
स्थानं न ददाति, अवकाशं न ददाति, तादृश परिपालन दक्षः सः। अतः शत्रवः पूर्वं तेषां मनसि संतापः आसीत्। इदानीं दिलीपस्य अपेक्षया रघोः सामर्थ्यं तु अधिकमस्ति, तस्य प्रतापः तु अधिकः अस्ति। अतः पूर्वतन संतापः इदानीम् अधिकः जातः। तदेव वदति कालिदासः, पूर्वं प्रधूमितः राज्ञां हृदये अग्निः इव उत्थितः। राज्ञां हृदये, शत्रूणां हृदये इत्यर्थः। पूर्वं प्रधूमितः नाम दिलीपस्य काले तेषां मनसि संतापः आसीत् एव। धूमः इव आसीत्। किन्तु यदा रघुः इदानीं सिंहासनम् अलङ्करोति, राज्यपरिपालनं करोति इति वार्तां ज्ञातवन्तः, तदा अग्निः इव उत्थितः। उत्थितः अग्निः इव। तत्र तर्कशास्त्रे एकवाक्यं वदन्ति, एकवाक्यं तार्किकाः वदन्ति, यत्र यत्र धूमः तत्र तत्र वह्निः अग्निः इति। यदा अग्निः भवति, अत्र अग्निः अस्ति इति कथं जानीमः? दूरात् अपि ज्ञातुं शक्नुमः। कथं? धूमात्। धूमः अस्ति चेत् अग्निः अस्ति इति ज्ञातुं शक्नुमः। सामान्यं तमिळ् भाषायामपि लोकोक्तिः अस्ति, नेरुप्पु इल्लाम पुगैयादु इति वदामः। कारणं किम्? अग्निः धूमः द्वयोः अन्योन्य आश्रयः अस्ति। अग्निः अस्ति चेत् तत्र धूमः भवति इति। धूमं दृष्ट्वा अत्र अग्निः अस्ति इति ज्ञातुं शक्नुमः इति। किन्तु आधुनिककाले छात्राः बहु समर्थाः, चतुराः छात्राः। यदा वयं तर्कसङ्ग्रहं पाठयामः, तत्र यत्र यत्र धूमः तत्र तत्र वह्निः यथा महानसे इति भवति, नाम पाकशालायाम् इति। आधुनिकछात्राः वदन्ति एतत् असत्यं वाक्यमस्ति, नाम उदाहरणं समीचीनं नास्ति। इदानीं पाकशालायाम्, आधुनिककाले पाकशालायाम् अग्निः अस्ति, धूमः एव नास्ति इति वदन्ति। किन्तु अन्यत्र सामान्यतया वयम् अग्निः अस्ति चेत् तत्र धूमः अपि भवति। यदि धूमः अधिकः भवति, अग्निः न्यूनं भवति। यदा अग्नेः वर्धनं भवति, ज्वाला वर्धिता भवति, प्रकाशः अधिकः भवति, तथा धूमः न्यूनः भवति, कदाचित् धूमः न भवति। तदेव सामान्य स्वभावः अस्ति, शास्त्रीयम् अस्ति। वदति कालिदासः, राज्ञां हृदये, पूर्वं नाम दिलीपकाले, प्रधूमितः धूमरूपेण यः संतापः आसीत्, सः संतापः उत्थितः, अग्निः उत्थितः इव। यथा अग्निः इतोपि ज्वलति, तस्य ज्वाला अधिका भवति, एवं दिलीपकाल अनन्तरं यदा रघुः
महाराजः जातः इति वार्तां श्रुतवन्तः ज्ञातवन्तः तदा शत्रुजनानां हृदये धूमः इदानीम् अग्निः इव चज्ज्वल्यमानः जातः इति वर्णयति कालिदासः। पूर्वम् इति पदं दिलीपकाले इति सूचयति। अतः दिलीपः अपि प्रतापवान् एव, शत्रूणां नियन्त्रणं करोति। शत्रवः दिलीपस्य राज्यं प्रति आगन्तुम् असमर्थाः। अतः दिलीपस्य आज्ञया एव ते तिष्ठन्ति। आज्ञाम् उल्लङ्घनं कर्तुं ते असमर्थाः। इदानीं रघुः सामर्थ्यं ज्ञात्वा इदानीं रघुः महाराजः जातः इति यदा वार्तां ज्ञातवन्तः तदा तेषां हृदये संताप अग्निः वर्धितः जातः। दिलीपानन्तरं राज्ये तं प्रतिष्ठितं निशम्य, तं नाम अत्र रघुं प्रतिष्ठितं स्थापितं नियुक्तम् इति निशम्य ज्ञात्वा पूर्वं राज्ञां हृदये, राज्ञां नाम अत्र शत्रूणाम् इत्यर्थः, शत्रुराज्ञां शत्रूणां हृदये मनसि चित्ते प्रधूमितः प्रकर्षेण धूमयुक्तः दुःखम् इत्यर्थः, संतापः इत्यर्थः। संतापः इदानीम् उत्थितः वर्धितः, नाम अग्निः अन्तः अस्ति, बहिः धूमः भवति, किन्तु इदानीम् अग्नेः प्रकाशः अधिकः यदा भवति धूमः न दृश्यते, अग्नेः ज्वाला एव दृश्यते। अतः अग्निः उत्थितः, अग्निः उत्थितः अन्तः अस्ति, गूढः अस्ति अग्निः, धूमः आवृतः अस्ति। यदा अग्नेः शक्तिः अधिका भवति तदा धूमः आगच्छति, ज्वाला एव प्रकाशः एव आगच्छति किल। अग्निः उत्थितः इव अभवत्। नाम श्लोकस्य तात्पर्यं किम्? दिलीपस्य कालानन्तरं, नाम दिलीपः वानप्रस्थं गतवान्, तदनन्तरं राज्यपरिपालनार्थं रघुः इदानीम् अस्ति। एतं विषयं ज्ञात्वा शत्रुजनानां मनसि पूर्वतन अपेक्षया संतापः अधिकः जातः। तत्र इव इति शब्दः अस्ति, गत श्लोके दृष्टवन्तः, तत्र उपमालङ्कारः इति, तत्र उत्प्रेक्षा इति अलङ्कारः अस्ति, तत्रापि इव शब्दः आगच्छति। सामान्यम् उत्प्रेक्षायां कवेः कल्पना भवति, कवेः कल्पना अथवा सः स्वकीयं चिन्तनं तत्र कारणं तत्र निवेदयति। कवेः अभिप्रायः कविदृष्ट्या तत् भवति। अत्र श्लोके शत्रूणां संतापः अथवा दुःखं वर्धितं, संतापः वर्धितः, तदेव तात्पर्यं किल। तदेव वक्तुमिच्छति, तदेव वक्तव्यं। किन्तु कालिदासः किं करोति? तस्य स्थाने
सः स्वयं एक कल्पनां करोति तस्य कारणं किं वर्धनस्य दुःखवर्धनस्य कारणं किं रघोः सामर्थ्यं प्रतापः रघोः प्रतापात् शत्रूणां तापः वर्धितः संतापः वर्धितः अतः अग्निः किं करोति नाशयति किल शत्रूणां नाशनं कर्तुं सामर्थ्यमस्ति रघोः पूर्वमपि दिलीपस्य सामर्थ्यम् आसीत् तस्य अपेक्षया एतस्य दिलीपस्य अपेक्षया एतस्य रघोः सामर्थ्यम् इतोपि अधिकम् अतः साक्षात् संतापः वर्धितः इति कथनस्य स्थाने अग्निः उत्थितः इव इति काल्पनिकं कारणम् उक्तवान् अस्ति कालिदासः अतः अत्र इव इति शब्दः उत्प्रेक्षालङ्कारं सूचयति इति वयं स्मरामः अग्रिमसन्दर्भे उत्प्रेक्षालङ्कारस्य लक्षणं किं कथम् अन्य उदाहरणम् एतस्य उदाहरणस्य सम्बन्धः एतत् सर्वम् अग्रे पश्यामः पुनः एकवारं श्लोकं दृष्ट्वा अग्रिमं श्लोकं प्रति गच्छामः दिलीपानन्तरं राज्ये तं निशम्य प्रतिष्ठितं पूर्वं प्रधूमितो राज्ञां हृदयेऽग्निरिवोत्थितः इदानीम् अग्रिमः श्लोकः तृतीयश्लोकः पुरुहूत ध्वजस्येव तस्योन्नयनपङ्क्तयः नवाभ्युत्थानदर्शिन्यो ननन्दुः सप्रजाः प्रजाः पदच्छेदः पुरुहूत ध्वजस्य इव तस्य उन्नयन पंक्तयः नव अभ्युत्थान नवाभ्युत्थान दर्शिन्यः एकं पदं ननन्दुः सप्रजाः प्रजाः अत्र ननन्दुः इति क्रियापदम् बहुवचने प्रथमपुरुष बहुवचने अस्ति अतः कर्ता अपि बहुवचने भवति अस्मिन् श्लोके बहुवचन पदानि कानि सन्ति उन्नयन पंक्तयः बहुवचने नवाभ्युत्थान दर्शिन्यः सप्रजा हरि ओम् सप्रजाः प्रजाः सर्वं बहुवचने एव संभाषणम् इदानीं प्रधानतया अत्र प्रजाः एव प्रधानकर्ता अस्ति प्रजाः नाम अत्र जनाः इत्यर्थः नागरिकाः देशीयाः जनाः पौराः ननन्दुः सन्तुष्टाः आसन् प्रजाः ननन्दुः कीदृशाः प्रजाः अन्यपदानि सर्वाणि नाम पूर्वोक्तानि बहुवचनपदानि सर्वाणि प्रजाः इति शब्दस्य
विशेषणपदानि उन्नयनपङ्क्तयः प्रजाः नवाभ्युत्थानदर्शिन्यः प्रजाः सप्रजाः प्रजाः। यद्यपि बहुवचनपदानि बहूनि सन्ति तत्र प्रजाः इति शब्दः प्रधानः अस्ति। अतः प्रजाः ननन्दुः इति स्वीकुर्मः। यदा वाक्यम् इतोपि वाक्यस्य दीर्घीकरणं कुर्मः विशेषणयोजनेन तदा अर्थबोधः अपि भवति। प्रजाः किं कुर्वन्ति? उन्नयनपङ्क्तयः नवाभ्युत्थानदर्शिन्यः सप्रजाः। एकम् एकं पदं पश्यामः। सप्रजाः इति अस्ति। सप्रजाः प्रजाः, सप्रजाः प्रजाः। अत्र प्रजाशब्दस्य अर्थद्वयम् अस्ति। प्रजा नाम जनः इति एकः अर्थः, सन्ततिः इति अपरः अर्थः। अतः प्रजाः इति श्लोके यः शब्दः अस्ति तस्य शब्दस्य अर्थः जनाः इत्यर्थः। कीदृशाः जनाः? सप्रजाः, प्रजासहितः, सहिताः जनाः। नाम अत्र सप्रजाः, अत्र प्रजा इति अस्ति किल, तस्य अर्थः सन्ततिः इत्यर्थः। प्रजा सहितः, प्रजाभिः सहिताः ते ताः प्रजाः। तः सप्रजाः पुत्रपौत्रैः युक्ताः प्रजाः। ननन्दुः, अतः प्रजाः ननन्दुः, ननन्दुः, सप्रजाः प्रजाः ननन्दुः। किंचित् वाक्यं दीर्घं जातम्। पुनः एकं विशेषणं योजयामः। नव अभ्युत्थानदर्शिन्यः। नव नाम नूतनम्, अभ्युत्थानम् अभ्युपगमम्, उदयः अभ्युदयः, अभ्युन्नतिम्, उत्थानं नाम उन्नतिः, उन्नतिम्, अभ्युदयम् पश्यन्ति जनाः। अतः नूतनतया सिंहासने उपविष्टः अस्ति रघुः, तस्य अभ्युदयं दृष्टा पश्यन्तः सन्ति जनाः। नव अभ्युत्थानदर्शिन्यः। दर्शिनी तस्य स्त्रीलिंगं दर्शिनी, दर्शी स्त्रीलिंगं दर्शिनी। तत्र तस्य बहुवचनं दर्शिन्यः। ये जनाः रघोः अभ्युत्थानं पश्यन्ति,
तस्य अभ्युदयं पश्यन्ति, तस्य अभ्युन्नतिं पश्यन्ति। ते नव अभ्युत्थान दर्शिन्यः सप्रजाः प्रजाः ननन्दुः। कथं पश्यन्ति? पुनः एकं विशेषणमस्ति, उन्नयन पंक्तयः। नेत्रेणैव पश्यामः किल, अतः नेत्रम् उपरि गच्छति, विशालं भवति। उल्लसित नयनं, नयनानां पंक्तिः, अतः उन्नयन पंक्तयः। उन्नयन पंक्तयः प्रजाः विशाल नेत्रेण पश्यन्तः सन्ति ते। अतः उन्नयन पंक्तयः सप्रजाः प्रजाः ननन्दुः। इदानीं नव अभ्युत्थान दर्शिन्यः प्रजाः, कस्य नव अभ्युत्थान दर्शिन्यः? तस्य नाम रघोः। तस्य रघोः नव अभ्युत्थान दर्शिन्यः कथं दर्शनं कुर्वन्ति? उन्नयन पंक्तयः। नेत्रं सम्यक् विशालरूपेण संस्थाप्य पश्यन्ति। अनन्तरं केवलं प्रजाः पश्यन्ति वा, सकुटुम्बं पुत्र पौत्र सहितं ते पश्यन्ति। अतः सप्रजाः प्रजाः दृष्ट्वा ननन्दुः, तेषाम् आनन्दः, ते आनन्दम् अनुभवन्ति। पूर्वस्मिन् श्लोके दुःखम् अनुभवन्ति इति उक्तवान् कालिदासः, किन्तु के दुःखम् अनुभवन्ति? शत्रुजनाः दुःखम् अनुभवन्ति। किन्तु अत्र प्रजाः, रघोः प्रजाः आनन्दम् अनुभवन्ति। यदा रघुः महाराजः जातः इति ज्ञात्वा तेषाम् आनन्दः अस्ति। एवं वदामः चेत् दिलीपकाले दुःखम् अनुभवन्तः इत्यर्थः वा? न, दिलीपस्य कालेपि आनन्दः आसीदेव, किन्तु इदानीं रघोः गुणं पराक्रमं सर्वं ज्ञात्वा, ओ निश्चयेन एषः इतोपि प्रतापवान् अस्ति, अस्माकं संरक्षणम् इतोपि सम्यक् करोति इति सन्तोषः भवति। अतः एव तेषाम् आनन्दः अस्ति। तस्य रघोः नव अभ्युत्थान दर्शिन्यः उन्नयन पंक्तयः सप्रजाः प्रजाः ननन्दुः। अत्र एक उदाहरणं ददाति कालिदासः। पुरुहूत ध्वजस्य इव। पुरुहूतः नाम इन्द्रः इत्यर्थः। ध्वज वयं जानीमः, ध्वजः इति देवालयेषु यदा ब्रह्मोत्सवः भवति, प्रथम उत्सवः अपि ध्वजारोहणम् इति। अनन्तरं सर्वेषु राज्येषु, इदानीं भारते यदा स्वतन्त्रदिनम् अस्ति तदा किं कुर्वन्ति? ध्वजारोहणं कृत्वा उत्सव आचरणं कुर्वन्ति। पूर्वस्मिन् काले इन्द्रोत्सवः इति आचरन्ति। सिलप्पदिहारमध्येपि एषः विषयः उक्तः अस्ति। पुरुहूतध्वजस्य इव नाम राज्यस्य सौकर्यार्थं मंगलार्थं जनाः
राजसभायाः पुरतः भवनस्य पुरतः ध्वजारोहणम् इन्द्रध्वजस्य आरोहणं कृत्वा ते उत्सव आचरणं कुर्वन्ति इति पुराणेषु एषः विषयः उक्तः अस्ति। एवं यदा कुर्वन्ति तदा वृष्टिः भवति। यदा वृष्टिः भवति तदा सस्यानाम् उत्पत्तिः भवति, तदा आहारस्य क्लेशः न भवति, जीवनं सुखकरं भवति। अतः वृष्टिनिमित्तं देशस्य सुभिक्षनिमित्तं इन्द्रध्वजस्य आरोहणं कृत्वा ते किं कुर्वन्ति? उत्सवाचरणं कुर्वन्ति। पुरुहूतध्वजस्य अभ्युत्थानदर्शिन्यः उन्नयनपङ्क्तयः प्रजाः सप्रजाः प्रजाः ननन्दुः। नाम यदा ध्वजारोहण इन्द्रध्वजारोहण कार्यक्रमः भवति तदा जनानां सन्तोषः भवति। केवलं ज्येष्ठाः इति न, तेषां कुटुम्बजनाः, पुत्राः पौत्राः पुत्र्यः दौहित्र्यः सर्वे मिलित्वा आनन्दम् अनुभवन्ति। तदा यदा ध्वज आरोहणं कुर्वन्ति, ध्वजपटः तु उपरि भवति, तस्य दर्शनं कुर्वन्ति, वयमपि प्रणामं कुर्मः किल ध्वजं दृष्ट्वा। अतः उपरि पश्यन्ति उन्नयनपङ्क्तयः, तेषां दृष्टिः उपरि अस्ति। एतस्य उत्सवस्य ध्वजारोहण उत्सवस्य कारणं किम्? अभ्युत्थानं, राज्यस्य सौभाग्यं, सुभिक्षम्। अतः अग्रे सुभिक्षं भविष्यति, वृष्टिः भविष्यति, तेन कारणेन सुभिक्षं भविष्यति देशे इति उद्देशेन ते इन्द्रध्वजस्य आरोहणं कृत्वा ध्वजारोहणं कृत्वा आनन्दम् अनुभवन्ति। यथा पुरुहूतध्वजस्य नव अभ्युत्थानदर्शिन्यः उन्नयनपङ्क्तयः सप्रजाः प्रजाः ननन्दुः, तथा तस्य रघोः नव अभ्युत्थानदर्शिन्यः उन्नयनपङ्क्तयः सप्रजाः प्रजाः ननन्दुः। एवम् अत्र उपमालङ्कारस्य प्रयोगः महाकवि कालिदासेन कृतः अस्ति। एतस्मिन् विषये अग्रिमवर्गे पुनस्मारणं कृत्वा अग्रिमश्लोकान् वयं पठामः। एकवारं तृतीयं श्लोकं पठित्वा वर्गस्य समापनं कुर्मः। पुरुहूतध्वजस्येव स्वस्योन्नयनपङ्क्तयः नवाभ्युत्थानदर्शिन्यो ननन्दुः सप्रजाः प्रजाः। वदतु संस्कृतं, जयतु भारतं। नमस्कारः।